ओम हरि ओम। सर्वेभ्यः नमो नमः। अद्यतनस्य चलच्चित्रप्रसारिणी श्रृङ्खलायां भवतां सर्वेषां प्रियदर्शकानां हार्दिकं स्वागतम् अभिनन्दनम्। अहमस्मि गणेशरामभगतः। अद्य अस्माकं मध्ये समागतः वर्तते श्रीमान् संजय गुप्ता महोदयः। अहं महोदयाय हार्दिकम् अभिनन्दनं स्वागतं करोमि। धन्यवाद महोदय। महोदय, अहं सर्वप्रथमं निवेदयामि यत् स्वस्य परिचयं यच्छतु, पुनः वार्ताम् अग्रे प्रसारयिष्यामः। हाँ महोदय, सर्वेभ्यः पुनः नमो नमः। मम नाम संजय गुप्ता अस्ति। अहं रायगढ़ मंडलस्य पुसौर जनपदस्य एकः लघुग्रामः अस्ति आमापाली, तत्र अहं निवसामि। मम कार्यक्षेत्रः अस्ति शासकीय उच्चतर माध्यमिक विद्यालयः पुसौरम् अस्ति। तत्र अहं व्याख्याता पदे पदस्थोऽस्मि। मम विषयः अस्ति संस्कृतं। महोदय, मया श्रुतं यत् SCERT प्रशिक्षण केंद्रे रायपुरे अधुना सम्पद्यमानं प्रशिक्षणं यत् कक्षा षष्ठ्याः यत् नवीनं संस्कृत पाठ्यपुस्तकं निर्मितम् अस्ति, तस्य सम्बन्धितविषये प्रशिक्षणम् अभवत्। तत्र भवान् किमपि प्रशिक्षकरूपेण कार्यं कृतवान् इति? आं महोदय, इदानीं नवीन शिक्षानीतेः क्रमे प्रथमा कक्षा, द्वितीया कक्षा, तृतीया कक्षा तथा च षष्ठी कक्षा इत्यनयोः इत्येषां पाठ्यपुस्तकानां परिवर्तनम् अभवत्। NCERT द्वारा परिवर्तित पुस्तकस्य 5-10-20% यावत् परिवर्तनं कृत्वा सम्पूर्ण NCERT पुस्तकं SCERT अपि गृहीतवन्तः। तत्र वयं कार्यं कृत्वा इदानीम् आगामी वर्षे अस्माकं राज्ये अपि षष्ठी कक्षायाः प्रथमकक्षायाः द्वितीया कक्षायाः पाठ्यपुस्तक परिवर्तनं भविष्यति। तस्मिन् क्रमे इदानीं 29 दिनाङ्कतः मई मासस्य 24 दिनाङ्कपर्यन्तं प्रशिक्षणम् अभवत्। तत्र अहं स्रोतशिक्षकरूपेण प्रशिक्षकरूपेण कार्यं कृतवान्। दर्शकानां कृते भवान् ज्ञापयतु यत् तस्य प्रशिक्षणस्य का प्रासंगिकता वर्तते, आवश्यकता वर्तते का इति? महोदय, तस्य प्रासंगिकता, प्रशिक्षणस्य प्रासंगिकता तु अस्ति एव। प्रशिक्षणं मध्ये मध्ये समये समये शिक्षकाणां कृते आवश्यकता भवति एव। इदानीं नूतन शिक्षा नीति क्रमे पाठ्यपुस्तक परिवर्तितं भवति। तदर्थं नूतन पाठ्यपुस्तकस्य अवधारणा स्पष्टीकर्तुं, नूतन शिक्षानीतेः उद्देश्यं स्पष्टीकर्तुं, राज्य पाठ्यचर्यायाः विषये अपि किं नूतनाः विषयाः सन्ति तेषां सम्यक् रूपेण अवगन्तुं प्रशिक्षणस्य तु आवश्यकता अस्ति एव। तर्हि तत्र भवता यदुक्तं राष्ट्रीयशिक्षानीति इति, तं विषयं किञ्चित् दर्शकानां कृते विवृणोतु। राष्ट्रीय शिक्षा नीति, भवान् तो विद्वान् अस्ति, भवान् जानाति एव। अस्माकं भारतवर्षः पुरातनकाले विश्वगुरुः इति नाम्ना विख्यातः आसीत्। तथा च स्वर्णपक्षी सदृशः जनाः पूर्वस्मिन् समये कथयन्ति
पूर्वस्मिन् समये भवत् आसीत् अस्माकं देशः। तस्य कारणमेव अस्माकं सुदृढ समुन्नत शिक्षानीतिः एव आसीत्। तदा गुरुकुल शिक्षानीतिः आसीत्। आम् गुरुकुल शिक्षा नीति मध्ये या व्यवस्था अस्ति तया व्यवस्थया छात्राः विद्या अध्ययनं कृत्वा विद्या अध्ययनम् अनन्तरं कदापि वृत्तिहीनाः न भवन्ति। तस्मिन् समये आम् तस्य अनुकरणं कुर्वन् एव इदानीं नूतन शिक्षानीतिः संकल्पना कृतवन्तः अस्माकं विद्वांसः। यदि वयं चिन्तयामः, स्वतंत्र भारते प्रथम शिक्षा नीतेः स्थापना 68 वर्षे अभवत्। प्रथम शिक्षा नीतेः उद्देश्यम् आसीत् 14 वर्षीय बालानां समग्ररूपेण विद्यालये पञ्जीयनं कर्तुं, तेषां शिक्षायाः तेषां कृते व्यवस्थां कर्तुं लक्ष्यमासीत्। पुनश्च क्रमे द्वितीय शिक्षा नीति आगता 87 उत्तर 90 वर्षे आम् द्वितीय शिक्षा नीतिः आगता। द्वितीय शिक्षा नीति मध्ये शिक्षायाः प्रचार प्रसार संपूर्ण रूपेण कथं भवेत्, देशे विभिन्न वर्गाणां मध्ये या भेदभावः अस्ति तस्य निराकरणं कथं भवेत्, शिक्षायाः उद्देश्यमासीत् तदा द्वितीय शिक्षा नीतेः। आम् इदानीं नूतन शिक्षा नीति तृतीय शिक्षा नीति रूपेण इदानीं 20 उत्तरं 2000 वर्षे संकल्पिता इयं नीतिः अस्ति। अस्य नीतेः उद्देश्यम् अस्ति आधुनिक भारत, सशक्त भारत कथं भवेत्, अस्माकं युवा कथं सशक्ताः भवेत्, कोऽपि देशस्य वास्तविक क्षमता वास्तविक बलं तस्य देशस्य युवा एव भवन्ति। तद् अनुकरणं कृत्वा तत् चिन्तयित्वा अस्माकं विद्वांसः बालानां सर्वाङ्गीण विकासार्थं नूतन शिक्षा नीतेः संकल्पनां कृतवन्तः। किं वा सम्प्रति यथा संस्कृतभाषायाः दशा परिदशा अस्ति, तया भाषया किं सम्प्रति भौतिकयुगे वैज्ञानिकयुगे तया भाषया किमपि भवितुं शक्नोति? यतोहि कथयन्ति यत् संस्कृतभाषा मृतभाषा वर्तते, तर्हि अधुना वैज्ञानिकयुगे संस्कृतभाषायाः उपयोगिता आवश्यकता वर्तते वा? संस्कृतभाषायाः उपयोगिता तो मानव प्राणिनां हितार्थम् एव संस्कृतभाषायाः आवश्यकता अस्ति। जनाः मिथ्या वदन्ति संस्कृतभाषा मृत भाषा। संस्कृतभाषा मृत भाषा नास्ति। संस्कृतभाषा मृत संजीवनी भाषा वक्तुं शक्यते। अमृत भाषा मृत व्यक्तेः अपि संजीवनं प्राप्य जीवितं भवितुं शक्नोति। संस्कृत भाषायाः तादृश क्षमता अस्ति। अतः संस्कृत भाषा मृत भाषा नास्ति, संजीवनी भाषा अस्ति। मृत व्यक्तेः कृते अपि जीवनं ददाति। एवमपि वदन्ति संस्कृत भाषा केवलं पंडितानां भाषा अस्ति। न, संस्कृत भाषा मध्ये पुरातन काले तो अस्माकं पुरातन वाङ्मयं यदि वयं पश्यामः तर्हि गणितस्य उत्पत्तिः संस्कृत भाषायाम् अस्ति। भवान् श्रुतवान् आर्यभट्टस्य नाम श्रुतवान्? आमां। वाराहमिहिर, अनेक गणितज्ञाः अनेक विद्वांसः संस्कृत भाषायाः आसन् तस्मिन् समये। तेषाम् इदानीं तेषां वाङ्मयः अस्ति, वाङ्मयः एव तेषां प्रमाणः अस्ति। तस्य अध्ययनं कृत्वा वयं सम्यक् कर्तुं वैज्ञानिक सिद्धान्त अवगन्तुं वयं पारयामः।
एका शङ्का वर्तते यत् अद्यतनस्य युवकाः आङ्ग्लप्रेमिणः सन्ति ते संस्कृतभाषां प्रति कथम् आकृष्टाः भविष्यन्ति इति प्रश्नः। संस्कृत भाषा तो समयः आगच्छति, संस्कृत भाषायाः क्रमः चलति, प्रयासः विद्वांसः चलति। संस्कृत भाषा संगणकस्य कृते बहु समीचीना भाषा अस्ति। अस्माकं विद्वांसः कार्ये प्रचलिताः, कार्ये संलग्नाः सन्ति। ते निरन्तरं प्रयासं कुर्वन्ति। अस्माकं शब्दकोशाः, अस्माकं धातुरूपाणि, अस्माकं प्रत्यय उपसर्ग कीदृशः वैज्ञानिक पद्धत्या शब्दनिर्माणं भवति तेषां समुन्नतरूपेण संगणक मध्ये स्थातुं प्रयासं निरन्तरं प्रचलति। पुनश्च संस्कृत भाषा मध्ये याः साहाय्येन संगणके अन्य कार्यम् अपि वयं सरलतया सम्पादयितुं सौविध्यं भविष्यति। वयं चिन्तयामः, वयं आशां कुर्मः, आशामहे वयं यत् भविष्यति काले संस्कृत भाषायाः वैशिष्ट्यं जनानां सम्मुखे परिलक्षितं भविष्यति। आम्, अस्तु, चर्चायाः अवसाने समयः कालः अस्ति। तर्हि प्रियदर्शकानां कृते अस्माकं तेषां कृते भवान् किं सन्देशं दातुम् इच्छति यत् संस्कृतस्य कृते ते किं कुर्युः, तेषां कृते किं कर्तव्यम् इति? इदानीं तु इदमेव अहं वक्तुम् इच्छामि। भविष्यति काले तु संस्कृत भाषा आगमिष्यति एव, किन्तु इदानीम् अधिका प्रचलिता नास्ति। तदर्थं जनाः विपरीतचिन्तनेन ग्रस्ताः भवन्ति। ते विपरीतचिन्तनं न कुर्वन्तु। प्रथमं तु गर्वम् अनुभवन्तु यत् अस्माकं देशे संस्कृत सदृशः एका समुन्नता सुदृढ़ा भाषा, वैज्ञानिकी भाषा अस्माकं निकटे अस्ति। भाषा एव नास्ति, भाषायाः समुन्नत विस्तृत वाङ्मयम् अपि अस्ति। तदर्थम् अस्माकं तु गर्वस्य विषयः अस्ति। सर्वे संस्कृत भाषायाः कृते गर्वम् अनुभवन्तु। पुनश्च अहं वदामि, प्रतिदिनम् अस्माकं निकटे, अस्माकं परम्परायाम्, अस्माकं साहित्यम् अस्ति श्रीमद्भगवद्गीता। तस्य एकं श्लोकं प्रतिदिनं यदि कोऽपि पठितुं शक्नोति चेत् अवश्यं पठनीयं। पुनश्च प्रतिदिनं किमपि एकं द्वे त्रि नव शब्दान् स्वसञ्चिकायां, पुस्तिकायाम्, अभ्यास पुस्तिकायां लेखनं कुर्वन्तु। यदि सम्भवः भवति चेत् संस्कृत भारत्याः आयोजिताः सम्भाषण कक्षायां गच्छन्तु। भविष्यं चिन्तयित्वा इदानीमेव सज्जां कुर्वन्तु। सम्भाषण कक्षां गच्छन्तु। सम्भाषणं संस्कृत भाषया सम्भाषणम् अवबोधयन्तु और पुनश्च स्वजीवनं धन्यं कुर्वन्तु। अस्तु, एषः महोदयः अस्माकं मध्ये आगतवान्। महोदयस्य अहं हार्दिकं साधुवादं धन्यवादं ज्ञापयामि। अस्माकं चर्चायाम् एषः समाप्ति कालः। अधुना चर्चां वयम् अत्रैव समापयामः। प्रियदर्शकाः, अस्मान् उत्साहवर्धनं कुर्वन्तु। वयं भवतां समक्षे एवमेव चलच्चित्रं निर्माय संस्कृतविषयस्य कृते, संस्कृतशिक्षणाय वयं प्रयत्नं कुर्मः। आगच्छन्तु, अस्माकं चैनल चलच्चित्रशृङ्खलां सब्स्क्राइब कुर्वन्तु। भवतां कृते बहुशः धन्यवादाः। पुनर्मिलामः। धन्यवादाः। नमो नमः। नमो नमः।